त्रिपुरसुन्दरी स्तोत्रम् ध्यानं बालार्कमण्डलाभासां चतुर्बाहां त्रिलोचनां पाशाङ्कुशसराश्चापान् धारयन्तीं शिवां भजे बालार्कयुततैजसां त्रिनयनां रक्ताम्बरोल्लासिनीं नानालङ्कृतिराजमानवपुषं बालेन्दुयुगशेखरां हस्तैरिक्षुधनुसृणीं सुमसरां पाशं मुदा बिभ्रतीं श्रीचक्रस्थितसुन्दरीं त्रिजगतामाधारभूतां भजे पद्मरागप्रतीकासां सुनेत्रां चन्द्रशेखरां नवरत्नलसद्भूषां भूषितापादमस्तकां पाशाङ्कुशौ पुष्पसरां दधतीं पुण्ड्रचापकं पूर्णतारुण्यलावण्या तरङ्गितकलेबरां स्वसमानाकारवेशकामेशाश्लेषसुन्दरां चतुर्भुजे चन्द्रकलावतंसे कुचोन्नते कुङ्कुमरागश्रोणे पुण्ड्रेक्षुपाशाङ्कुशपुष्पबाणहस्ते नमस्ते जगदेकमातः स्तोत्रम् श्रीं बीजेनादबिन्दुद्वितय शशिकलाकाररूपे स्वरूपे मातर्मे देहि बुद्धिं जहि जहि जडतां पाहि मां दीनदीनम् अज्ञानध्वान्तनाशक्षमरुचिरुचिरप्रोल्लसत्पादपद्मे ब्रह्मेशाद्यै सुरेन्द्रै सुरगणविनतै संस्तुतां त्वां नमामि कल्पो सम्परणकल्पितताण्डवस्य देवस्य कण्डपरशो परभैरवस्य पाशाङ्कुशैक्षवसरासनपुष्पबाणा ससाक्षिणी विजयते तव मूर्तिरेका ह्रीङ्कारमेवा तव नाम गृह्णन्ति एव मातः त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्संस्कृतौ यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने सह लोकपालैः ऋणाङ्कानलभानुमण्डललसच्छ्रीचक्रमध्ये स्थितां बालार्कद्युतिबासुरां करतलैः पाशाङ्कुशैः बिभ्रतीं चापं बाणमपि प्रसन्नवदनां कौसुम्बवस्त्रान्वितां तां त्वां चन्द्रकलावतं समकुटां चारुस्मितां भावये सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवी त्वदङ्घ्रिनरसिरुह्योः प्रणामः किञ्चित् स्फुरन्मकुटमुज्ज्वलमातपत्रं द्वौ चामरे च महतीं वसुधां दधाति कल्याणवृष्टिभिरिवावृतपूरिताभिः लक्ष्मी स्वयं वर्णमङ्गलदीपकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भक्तिमतां जनानां शिवशक्तिः कामाक्षितिरधरविशान्तकिरणः स्मरोऽहं सशक्रस्तदनुच परामारहरयः अमीहृल्लेखाभिस्तिस्त्रुभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामवयवतां कदा काले मातः कदय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्नेजनजलं प्रकृत्या मूकानामपि च कविताकारणतया सदा धत्ते वाणी मुखकमलताम्बूलरसताम्।